मन्यो विधद्वज्रसायकसः ओजः पुष्कति विश्वमानुषको साह्यामदा समार्यन्तया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विषयीळते मानुषीर्याः पाहिनो मन्योतमसा सजोषाः अभीहि मन्योतमसस्तवीगान्तपसा गुजा विजहि शत्रूणो अमित्रः वृत्रः दस्युः च विश्वावसोऽन्याभरात्पन्नः त्वं ह्यमन्यो अभिभूत्योजास्पजम्भूर्भावो अभिमातिशाहः विश्वचर्षणिः सहरिस्सः वानस्पास्वोजः पृतनासुधेः अभागः सन्नपपरे एतो अस्मितवक्रत्वात् विशस्य प्रचेतः तन्त्वा मन्यो कृतर्जहीळाहं स्वातनोर्बलदेया आयमेः अयन्ते अस्म्युपमेह्यर्वाङ् प्रतीचेनः सहुरे विश्वधायः मन्युभवियभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अविजयः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्सर्वस्यवस्थाणुर्भूताधरनिधनव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भुः शम्भुरादित्यः पुष्कराक्षो महास्मनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मामनस्त्वष्टास्तविष्टस्तविरोध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रकगुप्धाम पवित्रम् मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वर विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमोदराधरशः कृतज्ञः कृतरात्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्याणः प्रत्यग श्रियः कान्ताय कल्याणनखजेर्धयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसविभ्रमालोकसुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् मङ्गलम् गोसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् आसाद्यनगरीं दिव्यामसुचिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।